आदद्धारुतो समर्दजो विकानी त्वामर्नावान् वत्वदानाङ्करान्माः मान्तावे द्रपर्वतं वियार्द्वः श्रेजाद्धा राह आवायद्धानां वान्हान् ओ ये डा श्रायन्तैव सोराया विश्वादिन्द्रा सभाक्षाता वासो निजा तो जनिमा नियोजा आसां प्रतिभागन्नदी धीमः प्राति भागान्नाथ ह्यो धीमा ओ वा हे ओ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः जातवेदो लक्ष्मी मनभगामिनी यस्यां हिरण्यं विन्देयं रामश्वं पुरुषानः सर्वपूर्वं रथमद्यम् अस्ति नाद प्रमोदिनी श्रियन्देवीमुपह्वये श्रीं मा देवी स्मितां हिरण्यप्राकार मार्द्रां ज्वलन्तीं तर्पयन्तीं पद्मस्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदाराम् तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य तां त्वां रणे आदित्यवर्णे तपसोदिजातो वनस्पति तव वृक्षोऽथ बिल्वा तस्य फलानि तपसानुदन्तो माया दारायाश्चपा या अलक्ष्मी वैदुमां देवदग निर्दिजमणिना सह प्रातर्भूतस्मिन् कीर्तिबुद्धिं दधातु मे
मृत्यञ्च सर्वा व्यन्दमे गृहात् द्वारा नराधर्षाम् नित्यपुष्टाम् करेषिणीम् ईश्वरे त्वं सर्वभूतानां तामिह वक्मये श्रियम् पशूनां रूपमन्यस्य मये श्री कुले मातरं पद्ममालिनी आवास्रजन्द एक्दानि जिग्लित पदमे गृहे देवीं मातरं श्रियं वासय मे कुले लक्ष्मीं जातवेदो महावः आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेमं मालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो हिरण्यं प्रबोधङ्गामोधास्योस्वान् विन्देयं पुरुषानः पद्मप्रिये पद्मिनि हस्ते पद्मालये पद्मदलाय दाक्षी स्वप्रिये विष्णुमनोनुकूले तत्त्वादमध्वं मयि सन्धिदस्वाये जातश्रिया निरीयाय श्रियं वयो दुर्दभ्यो ददाति श्रियं वदाना अमृतत्वमायं भवन्ति सद्य समिदामितद्रौ श्रिय एवैनं तच्छ्रियामादधाति सन्दतमृतावशकृत्यं सन्दत्तं सन्धीयते प्रजया पशुभिः एवं वेद ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् भूमिर्भूम्ना जौर्वरिणान्तरे कम्महिद्वा उपास्ते देव्या
ध्यायाधधे आयङ्गो वज्रग्रमे अधरं मातरं पुनः वितरञ्च प्रयान् सुवहा दिवाग्मदं गायश्रिये प्रत्यस्य महद्युभिः प्राण नपान यन्दजरदिरो क्षणा व्यक्षन्महेशस्वहा श्रद्धपरोवप मञ्जुना यदवद्या सुकल्पमग्ने तत्पवपुनः स्तोत्तिमयामसे मन्युपरो तस्य पृथिवी मनुदध्वसे आदित्या विश्वे तद्देव वसवश्च समाभरन् दिने देवी वसुन्धरास्य वसुधा देवी आसवी ब्रह्मवर्चसपितॄणाम् श्रोत्रङ्गक्षर्मणा देवीरण्यगर्भिणि देवी प्रसूवरी सदने सत्यायने सीता समुद्रवती सावित्री अनो देवी मह्ययी महोदरणे महोव्यधिष्ठा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणे इन्द्रभद्रे यापिनी सरसिज देहा वायुमते जलशयने श्रियं धाराय सत्यन्दोपरिमेधिने परिदत्तं गाया विष्णुपत्ने महें देवीं माधवीं माधवप्रिया लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युत वल्लभां धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि शृण्वन्ति श्रोणाममृतस्य गोपा उपसृणामि वाचा देवीं विष्णुपत्नी मधुर्याम् अभिषाय जामः त्रेधा विष्णुरुगाय विचक्रमे दिवं पृथिवी अन्तरिक्षा तत्श्रोणैर्श्रवयच्छमाना पुण्यग्रश्लोक यजमानाय कृण्वति घृतपदे सविधराधिपत्ये पयस्वतेरन्ते राशानो अस्तु वादिशा मे
यमनोद बृहस्पतिर्मातरिष्वोदवाय सन्ध्ववानावाता अभिनो गृणन्तु दम्बो दिवो नरुण पृथिव्या अस्येषान जगतो विष्णुवने मित्रस्यं वरुणः भवद्वर्यमा सन्न इन्द्रो बृहस्पतिः विष्णुरुक्रमः नमो ब्रह्मणे नमस्देवायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मवति स्यामि वृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वाग्दारमवतु अवतु माम् अवतु वाग्दारम् ॐ शान्ति शान्ति शान्तिः मित्र संवरुणः विन्नो भवत्वर्यमा इन्द्रो बृहस्पतिः विन्नो विष्णुरुक्रमः ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् तमवादिशम् सत्यमवादिशम् तन्मामवि तद्वक्तारमावेद आविर्मा वक्तारम् ॐ शान्ति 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 सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करमावहै तस्मावधि तमस्तु मा विद्वि सवाय ॐ शान्ति शान्ति शान्तिः नमो वाचेयाचोदिता याचानुदिता तस्यै वाचे नमो नमो वाचे नमो वाच पतये नमर्षभ्यो मन्त्रगुभ्यो मन्द्रपदेभ्यो मामामृषयो मन्त्रकृतो मन्त्रपतयः पराधर्मावृषे मन्त्रकृतो मन्त्रपदे पराधाम् वैश्वदेवी वाचमुद्यासकं शिवावदस्तां जष्टां देवेभ्यः शर्मणेभ्यो सर्वपृथिवी सर्वविश्वमिदं जगत् सर्वचन्द्रस्य सूर्यस्य सर्व ब्रह्म प्रजापति ओदं वदिष्ये भुवनं वदिष्येदेदो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मात्
मावादं प्राणावानौ मावादेष्टं मधुमनेष्ये मधुजनेष्ये मधुमक्ष्यामि मधुमदिष्यामि मधुमदीं देवेभ्यो वादवत्यादगं स्रोहे प्रतिष्ठासे प्रतिष्ठावन्तो भूया मम प्रतिष्ठाया क्षेष्मह्य प्रतिष्ठस्व भूयात् योऽस्मान् द्वेष्टयं च वयं देष्मः
पूर्व असुव प्रपद्ये वायुं प्रपद्येनार्धां देवतां प्रपद्ये स्मानमाघणं प्रपद्ये प्रजापतेर्ब्रह्मघोषं ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षम् अवुर्वन्तरं बृहदग्नय पर्वतास्यजयावाद स्वस्त्या स्वस्ति त्वया स्वस्त्या स्वस्ति मानसानि पानो मृत्योर्मापादं प्राणापानौ मामादेशं मयि मेधां मयि प्रजा मयि अग्निस्तेजो दधातु मयि मेधां मयि प्रजा मयेन्द्रियं दधातु मयि मेधां मयि प्रजा मयि सूर्यो राजो दधातु युभिरक्तवेत्परिपादमस्मानरिष्टेभिरश्विना सौभगेभिः मित्रो वरुणो मामहन्त मदितिस्यन्दो पृथिवी उत चित्र आभवतु ते सदावृत सकाय सजिष्ठय सत्यो मदानां मगं विष्टोमस्थगन्धसा चिदारुजे वसु अभिगुणस्तगेनामभिताजरतॄणां भवा ज्योतिभिः वयस्वपर्णा उपसेधुरेन्द्रं प्रियमेधा ऋषयो नाधमाना निधयेव बद्धान्तिं करोमि शान्तिर्मे अस्तु शान्ति ये हस्मे चक्रे चन्द्रदे कदपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्म तेतानि मो तिष्ठन्तु मनो तिष्ठन्तु मामागच्छे चक्रे चन्द्रदे कदपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्म चेतानि मामाशिषुः स्वायुषो दोषधीनागु पदेनोत् अर्जन्यस्य सूक्ष्मे मोदस्था मामृतागुम् अनो तक्षक्षदेवहितं पुरस्तात् शुक्रमुच्चरते शतं जीवेम शरदशतं नन्दाम शरदशतं मोदाम शरदशतं भवाम शरदशतगं षडवाम शरदशतं प्रभ्रवाम शरदशतमजितास्याम शरदशतं
सूर्यम् यमुदगान् महतोन्नभा विभ्राजमानः सलिलस्य मध्यात् समारुषभो लोहिता सूर्यो विभश्चिन् मनसा पुनातु ब्रह्मण ज्योतिषि ब्रह्मण ब्रह्मण वपनमधिधारिधेयम् पृथिवी ब्रह्मणा महेधारितमेव नमः दन्दरिक्षं दिवन्दाधार पृथिवीगं सदेव यदहं वेद तदहं धारयामि माम वेदोऽधिविश्रदतु मेधामनीषे माविशतागं समीचे भूतस्य भव्य यावदध्ये सर्वमायुरयानि सर्वमायुरयानि यदास्तोदर्भ्यो महिगो त्रारुदागे भोयेष्टभागो अददे स्यामा हिताया उपनिषदं व्याख्यास्यामः अधिलोकमधिज्योतिषमधिविद्यमधि प्रथमध्यात्मा अदादिलोकम् योरुत्तररूपम् वायुसन्धानम् अदादिज्योतिषम् आदित्य उत्तररूपम् वैद्युतसन्धानम् अदादिविद्यम् अन्देवास्योत्तररूपम् प्रवचनसंधानम् अदाधिप्रजम् Ago
बन्धीयते प्रजया मनुभिः छन्दसार्वभो विश्वरूपः समेन्द्रो मेधया स्पृणोतु शरीरं मे विदर्शनम् कर्णाभ्यां भूरिविश्वमणघोषोऽसि मेधया पिहितः श्रुतं मे गोपाय अन्नपाने सर्वदा मे श्रिय लोमदां पशुभिः सह स्वाहायन्तो ब्रह्मचारिण यशो दिनेशानि स्वाहा प्रविधानि तस्मिन् सहस्रशाखे यदा प्रवधायन्ते एवं मां ब्रह्मचारिणः आदरायन्तु सर्वदा पृथिवी गोधि प्रमावाय प्रमापद्यस्व पृथिवा तासामहस्मैतां चतुर्थी प्रवेदयते मायिति स आत्मा गान्यन्य देवता भूरिति वा अयल्लोकः भुवयत्यन्तरिक्षं सुवरित्यसौ लोकः आदित्येन वाव सर्वे लोका महीयन्ते भूरिदिवा अग्निः भोगयति वायो महयति चन्द्रमा भूरिति वारुचः सुवनिति यजोगंसे ब्रह्मणा वाव सर्वे वेदा महीयन्ते भुवयत्यपानः चतुर्दश
ऊर्ध्वा शतस्रो या हृदयः तायो वेद वेद ब्रह्मा सर्वेऽस्मै देवा बलिमावहन्ति हृदयः तस्मिन् अयं पुरुषो मनोमयः अन्तरेण तालुके केन्द्रयोनिः व्यवोक्तशीर्षकपाले प्रतिष्ठति भुव इति वायो महिति ब्रह्मणि आप्नोति मनसस्पतिम् चक्षुष्पति श्रोत्रपतिर्विज्ञानपतिः तत्ततो भवति आकाशशरीरं ब्रह्मा अनानन्दम् शान्तिसमर्थममृतम् प्राचीनयो योपास्व पृथिव्यन्तरिक्षन्द्यो दिशो मान्तरधिषा निर्वायुरोदित्य चन्द्रमा नक्षत्राणि आपवोषधयो वनस्पतय आकाश आत्मा यधिभूता अदाध्यात्मा व्यानो हानवुदान समानः चक्षुश्रोत्रं मनोवाक् कर्ममागो सज्ञोस्रावासि मज्जा एतदधिविधाय ऋषिरवोचते वा इदगो सर्वं पान्ते नैव पान्दग्स्पृणोति ओमिति ब्रह्मा ओमितेदगं सर्वम् ओमित्येतदनु कृति अस्मवा अभ्यो श्रावये चाश्रावयन्ति ओमिति सामानि गायन्ते सोमिति शास्त्राणि जगो सन्ति ओमित्यध्वर्य प्रतिकरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्रह्मण प्रभक्षन्नः ब्रह्मोपाप्नवानिति ब्रह्मैवोपाप्नोति स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने अग्निहोत्रं च स्वाध्याय प्रवचने च अधिदयश्च स्वाध्याय प्रवचने मानुषं च स्वाध्याय
प्रजात स्वाध्याय प्रवचने च प्रवचनस्य स्वाध्याय प्रवचने च प्रजातेश्च स्वाध्याय प्रवचने च साध्यमिति साध्य आचार तपयिनि तपो नित्य पौरषष्ठे स्वाध्याय प्रवचने एवेति नागो कल्या तद्धि तपस्तद्धि तपः గంధము పూసే వేలే కమ్మని మేన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా గంధము పూసే వేలే కమ్మని మేన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా చూచే వేలే అప్పటప్పటికి అద్దము నీ మోము కంటే అపురూపమా అద్దము చూచే వేలే అప్పటప్పటికి అద్దము నీ మోము కంటే అపురూపమా ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా దగ్గరి కన్నుల కంటే కమలము ఘనమా గద్దరి కన్నుల కంటే కమలము ఘనమా గంధము పూసే వేలే కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా బంగారు విట్టే వేలి పడతి నీ మేనింద బంగారు నీ తను కాంతి ప్రతి వచ్చినా బంగారు విట్టే వేలే పడతి నీ మేనింద బంగారు నీ తను కాంతి ప్రతి వచ్చినా ఉంగరాలేటికి నీ ఒడికప్పు వేళ ఉంగరాలేటికి నీ ఒడికప్పు వేళ పెంగళి మణులోని వేలిగోర బోలున పెంగళి మణులోని వేలిగోర బోలున గంధము పూసే వేలే కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా సవరమేటికినే జడియు నీ నెరులకు సవరము నీ కొప్పు సరివచ్చినా సవరమేటికినే జడియు నీ నెరులకు సవరము నీ కొప్పు సరివచ్చినా ఇవల జవులు నీకు నేలే వెంకటపతి సవరని తెమ్మోవి సవి కంటేనా ఇవల జవులు నీకు నేలే వెంకటపతి సవరని కెమ్మోవి సవి కంటేనా గంధము పూసే వేలే కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా గంధ
ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ